प्रियाः छात्राः, भारतमहिमा इति पद्यभागं पश्यामः। महर्षि वेदव्यासेन विरचितं विष्णुपुराणं पुराणेषु अन्यतमम्। 18 पुराणानि महर्षि वेदव्यासः रचितवान्। तेषु 18 पुराणेषु इदम् एकम् अस्ति विष्णुपुराणम् इति। पुराणेऽस्मिन् ज्ञानं, कर्म, भक्तिः, उपासनम् इत्यादयः बहवो विषयाः प्रस्तुताः। अस्मिन् पुराणे, अस्मिन् विष्णुपुराणे इत्यर्थः, पुराणे के विषयाः प्रस्तुताः इति अत्र प्रदत्तं। ज्ञानं, ज्ञानकाण्डसम्बद्धविषयाः, कर्म, कर्मकाण्डसम्बद्धविषयाः, भक्तिः, भक्तियोगसम्बद्धविषयाः, उपासनम्, उपासनम् इत्यस्य देवताराधनम् इत्यादयः बहवो विषयाः प्रस्तुताः। भारतदेशस्य महिमा अत्र वर्णितः। अस्मिन् विष्णुपुराणे भारतदेशस्य महिमा वर्णितः। विष्णुपुराणस्य केचन श्लोकाः अत्र प्रदत्ताः। अस्मिन् भारतमहिमा इति पद्यभागे विष्णुपुराणस्य केचन श्लोकाः प्रदत्ताः। पराशरमुनिः मैत्रेयम् एतं विषयम् उपदिशति। पराशरमुनिः, विष्णुपुराणे मैत्रेयपराशरयोः संवादरूपः भागः अत्र प्रस्तुतः। पराशरमुनिः मैत्रेयम् एवम् उपदिशति। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद्भारतन्नाम भारती यत्र सन्ततिः इति प्रथमश्लोकः। पदच्छेदः एवमस्ति। उत्तरं यत् समुद्रस्य हिमाद्रेः च एव दक्षिणं वर्षं तत् भारतं नाम भारती यत्र सन्ततिः इति। अन्वयः: समुद्रस्य उत्तरं हिमाद्रेः दक्षिणं च यत् वर्षं तत् भारतं नाम वर्षं यत्र भारती नाम सन्ततिः वसति। समुद्रस्य उत्तरम् अर्थात् दक्षिण समुद्रस्य, भारतदेशस्य दक्षिणभागे यः समुद्रः वर्तते, हिन्दू महासागरः इति नाम्ना प्रसिद्धः, तस्य हिन्दू महासागरस्य उत्तरभागः हिमाद्रेः दक्षिणभागः। हिमाद्रिः हिमपर्वतः इत्यर्थः, हिमालयः। हिमालयपर्वतस्य दक्षिणभागे यः भूभागः वर्तते, वर्षम् इत्यस्य भूभागः इत्यर्थः। यः भूभागः अस्ति हिन्दूमहासागरस्य उत्तरभागे, हिमालयपर्वतस्य दक्षिणभागे यः भूभागः वर्तते, तस्य भूभागस्य भारतम् इति नाम अस्ति। यत्र, यस्मिन् भारतदेशे सन्ततिः भारती इति सन्ततिः वसति। भारती, भारतीयाः इति वदामः खलु, भारती नामिका सन्ततिः वसति। समुद्रस्य उत्तरं, दक्षिणದ ಸಮುದ್ರ, ಹಿಂದೂ ಮಹಾಸಾಗರದ ಉತ್ತರದ ಭಾಗದಲ್ಲಿ ಹಿಮಾದ್ರೇಃ ದಕ್ಷಿಣಂ, ಹಿಮಪರ್ವತದ, ಅದ್ರಿಃ ಪರ್ವತಃ ಇತ್ಯರ್ಥಃ, ಹಿಮಪರ್ವತದ ದಕ್ಷಿಣದಲ್ಲಿ ಯಾವ ವರ್ಷಂ ಭೂಭಾಗ ಇದೆಯೋ ಅದನ್ನು ಭಾರತ ಅಂತ ಕರೀತಾರೆ. ಅಲ್ಲಿ ಭಾರತಿ ಎಂಬ ಸಂತತಿ, ಅಂದರೆ ಅಲ್ಲಿಯವರಿಗೆಲ್ಲ ಭಾರತೀಯರು ಅನ್ನುವ ಹೆಸರು ಇದೆ. ಸಂಧಿಯನ್ನು ನೋಡುವುದಾದರೆ ಹಿಮ ಅದ್ರಿಹಿ ಹಿಮಾದ್ರಿಹಿ ಸವರ್ಣ ದೀರ್ಘ ಸಂಧಿಃ ಚ ಏವ ಚೈವ ವೃದ್ಧಿ ಸಂಧಿಃ ತತ್ ಭಾರತಂ ತದ್ ಭಾರತಂ ಇಲ್ಲಿ ಜಷ್ಟ್ವ ಸಂಧಿ. ಅಗ್ರಿಮ ಶ್ಲೋಕಂ
ಅಗ್ರಿಮ ಪಾಠಭಾಗೆ ಪಶ್ಯಾಮಃ.